पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। कल्पद्रुमः कल्पितमेव सूते सा कामधुक् कामितमेव दोग्धि चिन्तामणिश्चिन्तितमेव दत्ते सतां हि सङ्गः सकलं प्रसूते। कल्पद्रुमः कल्पितमेव सूते सा कामधुक् कामितमेव दोग्धि चिन्तामणिश्चिन्तितमेव दत्ते सतां हि सङ्गः सकलं प्रसूते। गच्छन् पिपीलिको याति योजनानां शतान्यपि अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति। गच्छन् पिपीलिको याति योजनानां शतान्यपि अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति। शोको नाशयते धैर्यं शोको नाशयते श्रुतं शोको नाशयते सर्वं नास्ति शोकसमो रिपुः। शोको नाशयते धैर्यं शोको नाशयते श्रुतं शोको नाशयते सर्वं नास्ति शोकसमो रिपुः। गौरवं प्राप्यते दानात् न तु वित्तस्य सञ्चयात् स्थितिरुच्चैः पयोदानां पयोधीनामधस्थितिः। गौरवं प्राप्यते दानात् न तु वित्तस्य सञ्चयात् स्थितिरुच्चैः पयोदानां पयोधीनामधस्थितिः। सद्भिस्तु लीलया प्रोक्तं शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम्। सद्भिस्तु लीलया प्रोक्तं शिलालिखितमक्षरम् असद्भिः शपथेनापि जले लिखितमक्षरम्। भवन्ति नम्रास्तरवः फलोद्गमैः नवाम्भुभिर्भूरिविलम्बिनो घनाः अनुद्धताः सत्पुरुषाः समृद्धिभिः स्वभाव एवैष परोपकारिणाम्। भवन्ति नम्रास्तरवः फलोद्गमैः नवाम्बुभिर्भूरिविलम्बिनो घनाः अनुद्धताः सत्पुरुषाः समृद्धिभिः स्वभाव एव एष परोपकारिणाम्। काष्ठादग्निर्जायते मध्यमानाद् भूमिस्थोऽयं घन्यमाना ददाति सोत्साहानां नास्त्यसाध्यं नराणां मार्गारब्धाः सर्वयत्नाः फलन्ति। काष्ठादग्निर्जायते मध्यमानाद् भूमिस्थोऽयं घन्यमाना ददाति सोत्साहानां नास्त्यसाध्यं नराणां मार्गारब्धाः सर्वयत्नाः फलन्ति। वयमिह परितुष्टा वल्कलैस्त्वं दुकूलैः सम इह परितोषो निर्विशेषो विशेषः। स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। वयमिह परितुष्टा वल्कलैस्त्वं दुकूलैः सम इह परितोषो निर्विशेषो विशेषः। स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। ऐश्वर्यस्य विभूषणं सुजनता शौर्यस्य वाक्यसंयमो ज्ञानस्योपशमः कुलस्य विनयो वित्तस्य पात्रे व्ययः।
अक्रोधस्तपसः क्षमा बलवतां धर्मस्य निर्व्याजता सर्वेषामपि सर्वकारणमिदं शीलं परं भूषणम् ऐश्वर्यस्य विभूषणं सुजनता शौर्यस्य वाक्यसंयमो ज्ञानस्योपशमः कुलस्य विनयो वित्तस्य पात्रे व्ययः अक्रोधस्तपसः क्षमा बलवतां धर्मस्य निर्व्याजता सर्वेषामपि सर्वकारणमिदं शीलं परं भूषणम्